गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम ओम सो अत्र अनन्तरं प्राणविषयम् उपासनमिदम् अल्वे अदे हेळबेका अदे अल्वे देवाः असुराः इति देवासुरयोः किमुच्यते विभागः देवानाम् देवानाम् अल्पसंख्याकत्वम् एंड असुराणाम् आधिक्यम् एतत् सर्वम् उक्तम्। अन्यस्य ते परस्परं स्पर्धापि आसीत्। देवाः उद्गीतेन असुरान् अत्ययाम इति अचिन्तयन्। उद्गीतेन असुरान् अत्ययाम इति ಅಂದರೆ ಅತ್ಯಯಾಮ ಇತ್ಯುಕ್ತೆ असुरान् अत्ययाम अतिक्राम्याम अतिक्रमणं कुर्मः। अतिक्रमणमित्युक्ते असुरान् अतिक्रम्य वयं स्वदेवभावं प्राप्नुयाम इति। स्वकीयदेवभावस्य प्राप्तये देवानां स्पर्धा। असुरैः सह देवानां स्पर्धा अत्र उक्तः। असुरान् अभिभूय स्वं देवभावं शास्त्रप्रकाशितं प्रतिपद्यामहे इत्युक्तवन्तः। उद्गीत इह अनन्तरम् अधुना उद्गीतकर्मपदार्थकर्तृस्वरूपाश्रयणं च ज्ञानकर्मभ्याम्। ज्ञानकर्मभ्यां किं भवति? उद्गीतकर्मपदार्थकर्तृस्वरूप आश्रयणं च। उद्गीत इति कर्म अत्र उद्गीत इति सामान्येन सामगाने उद्गीतं भवति, किन्तु स उद्गीतः अत्र नोक्तः। स उद्गीतः अत्र नोक्तः, केवलं भावनामात्रम्। अत्र उपासनमेव उच्यते। प्राणोपासन विषये उद्गीतमुच्यते अत्र। अत एव उद्गीतशब्दस्य अर्थः अन्यः एव अस्मिन् सन्दर्भे। अत एव उद्गीतकर्म वेम्ब उद्गीतकर्मकः इति देवाः करिष्यन्ति, तत् अग्रे आगमिष्यति। देवाः इत्युक्ते एकैक इन्द्रियस्य अधिष्ठानभूतदेवः। अत्र एकैक इन्द्रियस्य अधिष्ठानभूतदेवः किं करोति? तत्र किमुच्यते? प्राणोपासनविषये प्राणसंवादः इति कथा आयाति, आख्यायिका। संक्षेपेण अधुना वदामि, तदेव अवगम्यते यो अत्र पश्य। इयं चर्चा मन्त्राणाम् अर्थज्ञानस्यैव भवति। अर्थज्ञातुः ಅಂದರೆ ಮಂತ್ರಾನ್ ಪೂರ್ವಂ ಪಠಿತ್ವಾ ಆಯಾತಿ ಸ ಏವ ಇಮಾಂ ಚರ್ಚಾಂ ಅವಗಂತುಂ ಶಕ್ನೋತಿ। ತತ್ರ ಕಿಮುಕ್ತಂ? ಏಕೈಕ ಇಂದ್ರಿಯಸ್ಯ ಅಧಿಷ್ಠಾನ ದೇವೋ ಭವತಿ। ಪ್ರಾಣದೇವತಾ ಇತ್ಯುಕ್ತೆ ಮುಖ್ಯ ಪ್ರಾಣಃ, ದಟ್ ಪಂಚ ಪ್ರಾಣಾಪಾನಾದಿರೂಪ ಪ್ರಾಣಃ। ಸ ಪ್ರಾಣಾಪ್ರಾಣಾದಿರೂಪ ಪ್ರಾಣಃ ಪ್ರಜಾಪತಿಃ। ಇಂದ್ರಾದಯೋ ಇಂದ್ರಿಯ ಅಧಿಷ್ಠಾನ ರೂಪಾಃ ಇಂದ್ರಿಯ ಅಧಿಷ್ಠಾನ ಭೂತಾಃ ದೇವಾಃ। अत्र देवानां मध्ये संवादो भवति। संवाद इत्युक्ते परस्पर वादनं, भाषणमेव। तत्र देवाः किं कुर्वन्ति? वयम् उद्गीतेन वयम् अत्ययाम, असुरान् अत्ययाम इति। एकैकम् इन्द्रियाधिष्ठान एकैकदेवः उद्गानं कर्तुम् आरभते। उद्गीतकर्मान्तर्गत देवः आरभते। तदा किं करोति? सः स्वार्थाय गानं करोति। स्वार्थाय गानं करोति इत्युक्ते अधुना संक्षेपेण वदामि, अग्रे विस्तरेण आगमिष्यति। कथा विस्तरेण अत्र वर्ण्यते अस्मिन्नेव ब्राह्मणे। देवाः एकैक इन्द्रियाधिष्ठान चक्षुरधिष्ठानदेवः सूर्यः, एवं श्रोत्राधिष्ठानदेवः, एवं एकैक इन्द्रियस्य वागधिष्ठानः किमुच्यते अग्निः, एवं एकैक इन्द्रियस्य अधिष्ठानदेवः अस्ति। ते एकैकदेवः गानं करोमि इति ब्रूते। अन्ये देवाः वदन्ति अस्तु गानं कुरु इति।
स गानं कुर्वाणः किं करोति स्वार्थाय गानं करोति स्वार्थाय गानकरणम् इत्युक्ते को अर्थः उद्गीतगानम् इति गानकरणम् इत्युक्ते भोगबुद्ध्या करोति इन्द्रियेषु भोगबुद्धिर्भवति इन्द्रियेषु एकैकस्य इन्द्रियेण ज्ञानप्राप्तिकाले यद् चक्षुषा रूपं गृह्यते तद्रूपं अहो सुन्दरमस्ति इति अभिमानं करोति भोगबुद्धिर्भवति श्रोत्रेण श्रवणकाले यदा किमुच्यते मधुरं शृणोति मधुरशब्दं वा सङ्गीतं वा शृणोति अहो सुन्दरम् इति भोगबुद्धिं करोति सर्वमपि इन्द्रियं అంటే సర్వస్య ఇంద్రియస్య అధిష్టానదేవः एवम् एकैकोऽपि देवः अहं स्वार्थाय करोति तेन किं भवति असुराः आगत्य तस्य किं करोति वेदितुं प्रयतन्ते वेदितुम् इत्युक्ते पीडयितुं वेदितुं प्रयतन्ते तेन स पराजितो भवति असुराः आगत्य देवान् पीडयन्ति तदा देवाः पराजिताः भवन्ति कुतः स्वार्थपरत्वात् देवाः स्वार्थाय इत्युक्ते भोगार्थं गानं कुर्वन्ति एवं सर्वे अपि देवाः ಅಂದರೆ सर्वेषाम् इन्द्रियाणाम् अधिष्ठानदेवाः एवं पराजिताः भवन्ति असुरैः अन्ततो गत्वा मुख्यप्राणः आयाति मुख्यप्राणः इत्युक्ते प्राण एव प्राणः अहमपि गायामि इति आरभते यदा देवाः तं प्राणमपि पापेन वेदितुम् इच्छन्ति इत्युक्ते पापसंयोगं कर्तुम् इच्छन्ति अन्यदेवास्तु यदा अभिमानपूर्वकं स्वार्थाय आगानम् अकुर्वन् तदा असुराः आगत्य पापेन संयोजयन् अत्र यदा प्राणः अपि आगातुम् आरभत प्राणः अपि यदा आगातुम् आरभत तथैव पूर्ववत् असुराः आगत्य पापेन संयोजयितुं प्रायतन्त किन्तु ते प्राणस्य नित्यशुद्धत्वात् ते असुराः स्वयं पराजिताः अभूवन् असुराणां प्रयत्नः विफलो जातः अत्र प्राणविषये उभयं वक्तव्यं प्राणः शुद्धः कुत इत्युक्ते अत्र पश्य प्राणापानादि यत् प्राण इत्युक्ते नासिकायां यो प्राणः अन्तर्बहिर्गच्छति एवं प्राणः अपानः उदानः इति पञ्चप्राणाः ये अस्मत् शरीरे सन्ति प्राणनकाले अस्माकम् अभिमानं नास्ति चक्षुषा पश्यन् अभिमानं करोति अहं पश्यामि इति श्रोत्रेण शृण्वन् अभिमानं करोति अहं पश्यामि अहं शृणोमि अहं किमुच्यते स्पृशामि इत्यादिकं प्रत्येकस्मिन् इन्द्रिये जीवः अभिमानं करोति न केवलम् अभिमानं करोति तत्र प्राप्तं भोगमपि अनुभवति भोक्ता भवति तत्र इन्द्रियैः प्राप्तं ज्ञानं शब्दस्पर्शरूपरसगन्धान् अनुभवन् अभिमानं करोति किन्तु यदा प्राणिति इत्युक्ते प्राणव्यापारं करोति प्राणव्यापारे अभिमानं नास्ति प्राणव्यापारे अभिमानम् अस्ति किं सर्वेषाम् इन्द्रियाणां मूलतः प्राणशक्तिरस्ति स प्राणः स्वच्छः इत्युक्ते निरभिमानः प्राणनकाले अभिमानं नास्ति प्राणः निरभिमानी अस्ति अत एव शुद्धः स्वार्थं प्राणस्य प्राणनं स्वार्थाय न भवति सर्वेषाम् उपकाराय भवति सर्वेषाम् इन्द्रियाणां कः शक्तिं ददाति सर्वेषाम् इन्द्रियाणां शक्तिं प्राणः एव ददाति किन्तु प्राणः निरभिमानः यदा प्राणः प्राणिति स्वार्थाय न प्राणिति इन्द्रियं तु स्वार्थाय पश्यति स्वार्थाय शृणोति एकैकस्मिन् इन्द्रिये भोगबुद्धिरस्ति प्राणने भोगबुद्धिर्नास्ति निरभिमानः भोगरहितश्च अभोक्ता प्राणन कर्मकाले अभिमानं नास्ति भोगकाले भोगबुद्धिर्नास्ति
प्राणस्य भोगबुद्धिर्नास्ति। यदा प्राणः जीवति इन्द्रियाणां शक्तिं ददाति, निस्वार्थतया स कार्यं करोति। अभिमानरहितः भोक्तृत्वरहितः प्राणः। अत एव प्राणस्य शुद्धता गुण अस्ति, शुद्धत्वगुणमस्ति अल्लवे। एतत् विस्तरेण वर्ण्यते, किन्तु अस्य संक्षेपेण ज्ञानम् अपेक्षितम्। तदैव अत्र विस्तरेण चर्चा आयाति। ई चर्चा अवगम्यते यावत् यदा इयम् आख्यायिका पूर्वमेव ज्ञायते। आख्यायिका पूर्वमेव ज्ञायते, तदैव इयं चर्चा अवगन्तुं शक्यते। अत्र प्राणोपासनमिति अन्यापि चर्चा अत्र विस्तरेण आगमिष्यति। एतत् पैराग्राफ् अनन्तरमेव चर्चा भविष्यति, किन्तु अतनैव संक्षेपेण वदामि। प्राणः उपासनमित्युक्ते प्राणस्तु जडमात्रम्। जडमात्रमित्युक्ते सृष्टौ सृष्टम्। अत एव अत्र प्राणः इति ईश्वरस्य उपासनं वा प्राणस्यैव वा उपासनम् इत्युक्ते प्राणनाम्ना ईश्वरस्यैव उपासनं, प्रजापतेरेव उपासनं, हिरण्यगर्भस्य उपासनं। कुतः? पूर्वस्मिन् ब्राह्मणे दट् किमुच्यते, मृत्युः, हिरण्यगर्भः मृत्युः, अशनाया मृत्युः आत्मानं त्रिधा व्यभजत् इति अभूत्। किं त्रिधा व्यभजत्? अग्निं तृतीयं त्रिधा व्यभजत्। तत्र किमुच्यते, प्राणं तृतीयम्, आदित्यं तृतीयं, प्राणं तृतीयम्, अवशिष्टम् अग्निस्तृतीयम् इति। तृतीयमित्युक्ते तृतीयभागः। आत्मनः तृतीयभागम् आदित्यो भवति, तृतीयभागम् अग्निर्भवति, तृतीयभागं च प्राणो भवति। केवलं कल्पनामात्रं, तत् प्रजापतिरेव एवं रूपत्रयम् अभूदिति। तत्रैव पूर्वस्मिन् ब्राह्मणे आदित्योपासनम् अग्नि उपासनम् उक्तं, प्राणोपासनं नोक्तम्। उपरि आकाशे आदित्य अस्ति, अत्र अश्वमेधयागे अग्निरस्ति। अत एव अग्निं विश्वरूपत्वेन उपासनम्, आदित्यं विश्वरूपत्वेन उपासनं पूर्वस्मिन् ब्राह्मणे अग्निब्राह्मणे उक्तम्। किन्तु प्राणस्य उपासनं नोक्तं, किन्तु स प्राणस्तु प्रजापतिरेव इति तत्र उक्तम्। तत्र त्रिधा विभक्तम् इत्युक्ते त्रीणि रूपाणि अधारयत् इत्यर्थः। तत्र त्रिधा विभक्तम् इत्युक्ते विभजने तात्पर्यं नास्ति, विभागे तात्पर्यं नास्ति। विभागे कृते किं भवति? आंशिक एव भवति। विभागे कृते हिरण्यगर्भः किं भवति? अंशमात्रं भवति। अत्र अंशत्वे तात्पर्यं नास्ति। संपूर्णः हिरण्यगर्भः अग्निरूपेण अवतीर्णः, संपूर्णः हिरण्यगर्भः सूर्यरूपेण अवतीर्णः, आदित्यरूपेण अग्निरूपेण अवतीर्णः। त्रिधा व्यभजत् इत्युक्ते त्रिषु रूपेषु अवतीर्णः इत्यर्थः। त्रिषु रूपेषु आदित्यरूपेण, अग्निरूपेण, प्राणरूपेण यदा अवतरति तत् पूर्णोपि वायुः, पूर्णोपि प्राणः हिरण्यगर्भ एव, अग्निरपि हिरण्यगर्भ एव। तत्र अवतारः न तु अंशः। अत एव अग्निरूपेण अवतारः, आदित्यरूपेण अवतारः उक्त्वा तस्य उपासनं पूर्वस्मिन् ब्राह्मणे उक्तम्। किन्तु प्राणस्य उपासनं नोक्तं। प्राणस्य उपासनम् अस्मिन् ब्राह्मणे उद्गीतब्राह्मणे उच्यते। तत्र प्राणस्य महिमा उच्यते, यत्र प्राणः हिरण्यगर्भ एव इति आदौ उपादिशत्। आदौ उपदिष्टं प्राणः हिरण्यगर्भस्यैव अवतारः। अनन्तरं तस्यैव रूपमिति अवतारे, तस्यैव रूपं, तस्य विशुद्धिगुणवत्वा। विशुद्धिगुणः कस्य भवति? ईश्वरस्यैव विशुद्धगुणः भवति। जीवानां भोक्तृत्वात्, स्वार्थपरत्वात् जीवानाम् अशुद्धिरस्ति। कर्मणि अभिमानं करोति, कर्मकाले ईश्वरः अभिमानं करोति। ईश्वरः सृष्टेः काले, जगद् रचनाकाले, जगत् किमुच्यते रक्षणकालेपि, जगत् प्रवर्तनकाले, रक्षणमित्युक्ते प्रवर्तनं, चालनमित्यर्थः। जगत् रचनाकाले, जगत् प्रवर्तनकालेपि निरभिमानतया कार्यं करोति। तस्य कर्तृत्वाभिमानं नास्ति, फलमपि नास्ति। जीवानाम् उपकारायैव सृष्टिं करोति, जगच्च प्रवर्तयति। जीवानाम् उपकारायैव, स्वभोगो नास्ति, ईश्वरस्य भोगो नास्ति।
हिरण्यगर्भस्य भोगः नास्ति, जीवानामेव भोगः। अत एव अत्र प्राणरूपेण हिरण्यगर्भ एव अवतीर्णः। स प्राणः कुत्र अस्ति? सकलजगतः प्राणो अस्ति। कुत्र? सकलजगति यत् चलनरूपम् अस्ति तत् चलनं रूपं कालरूपः स तु प्राण एव। जगति तत्र परिवर्तनमस्ति, चलनं च अस्ति। सूर्यचन्द्रादयः चलन्ति, पृथ्वी च चलति। पृथ्वी चलति, सूर्यचन्द्रादयो चलन्ति, नक्षत्राणि चलन्ति, अन्यच्च परिवर्तयन्ति। पदार्थानां परिवर्तनमस्ति। एवं पदार्थानां परिवर्तनं चलनं च एतत् सर्वं प्राणस्यैव कर्म। तत् आदिभौतिकम्। आध्यात्मिकं तु अस्मत् शरीरे प्राणरूपेण स्थित्वा प्राणो अपि किं करोति? शरीरं रक्षति, इन्द्रियाणां शक्तिं इन्द्रियेभ्यो शक्तिं ददाति। इन्द्रियेभ्यः शक्तिं ददाति, शरीरं च रक्षति। एतत् सर्वं प्राणः एव करोति। स प्राणदेवता हिरण्यगर्भ एव प्राणरूपेण स्थित्वा तत्र जगत् प्रवर्तयति, अन्तः शरीरं च रक्षति। एतादृशप्राणः तत्र आदिभौतिकञ्च आदिदैविकञ्च उभयरूपेण स्थितः प्राणदेवता कर्तृत्वाभिमानरहितः, भोक्तृत्वाभिमानरहितः, निस्वार्थः, लोकस्य अनुग्रहमेव करोति। अत एव शुद्धत्वगुणवान् प्राणः। अत एव यदा प्राणः गायति, आगानं करोति इत्युक्ते स्वकार्यं करोति, लोकानुग्रहकार्यं करोति। इन्द्रियाणि यदा कार्यं स्वव्यापारं कुर्वन्ति, तदा इन्द्रियाधिष्ठानदेवाः अभिमानं कुर्वन्ति, भोगञ्च अभिलषन्ति, भोगञ्च अनुभवन्ति, उपभोगं कुर्वन्ति। तदा किं भवति? असुराः पापेन समयोजयन्। सो देवाः आगत्य इन्द्रियाधिष्ठानदेवेभ्यः देवान् पापेन समयोजयन्, ಅಂದರೆ पापसंयुक्ताः अभूवन् देवाः। अत एव एकैक इन्द्रियाधिष्ठानदेवः पापसंयुक्तः अभूत्, पापकलङ्कितः अभूत्। कुतः? कर्तृत्व अभिमानवशात्, भोगाभिमानवशात्। तदा यदा प्राणोपि आगातुम् आरब्धः, तदापि असुरैः स एव प्रयत्नः विहितः, किन्तु तत्र ते विफलो जातः। प्राणं पापेन संयोक्तुं यद्यपि ऐच्छन्, प्राणेन संयोक्तं प्रायतन्त, किन्तु तत्र प्राणसंयोजने विफलाः अभूवन्। के? असुराः। अनया आख्यायिकाः किं सिद्ध्यति? प्राणश्च शुद्धात्मा, प्राणः शुद्धः। अत एव प्राणोपासनां कुर्यात्। कस्य उपासनं कुर्यात्? प्राणस्य। प्राणः हिरण्यगर्भस्यैव अवतारः, स च शुद्धः। स कुत्र वर्तते? यदा जगत् चालयति, जगत् प्रवर्तयति, जगति सर्वत्र प्राणदेवता वर्तते, अस्मत् हृदयेपि प्राणो वर्तते। अयम् आदिभौतिकरूपेण आध्यात्मिकरूपेण यो प्राणदेवता वर्तते, स प्राणदेवता शुद्धरूपः, विश्वरूपः। अयं विश्वरूपः शुद्धश्च। एतादृशप्राणस्य उपासनं कुर्यात्, इदं तात्पर्यम्। एतावत् मनसि कृत्वा पठ्यते चेत् अवगम्यते। कदाचित् एवं भवति, पूर्वं मन्त्रान् पठित्वा, पूर्वं विद्यार्थिनः वेदमन्त्रान् गुरुमुखात् शिक्षित्वा संस्कृतज्ञाः अभूवन्निति तस्य संक्षेपेण अक्षरार्थं विज्ञाय तत्त्वविचाराय आगच्छन्ति स्म। अत्र ನೋಡಿ ಭಾಷಾಕಾರः ಮಂತ್ರಾನ್ ವಿದ್ಯಾರ್ಥಿ ಮಂತ್ರಾನ್ ಜಾನಾತಿ ಮಂತ್ರಾರ್ಥಂ ಜಾನಾತಿ इति अभ्युपगम्यैव भाष्यचर्चां करोति, भाष्ये विस्तृतचर्चां करोति। किन्तु आधुनिकाः आगामि मन्त्रान् न पठन्नेव, न अपठन् एवं किल। मन्त्रान् न पठन् मन्त्रार्थमपि न जानन्ति। अत एव अत्र तत् आख्यायिकां मनसि कृत्वा यदा अत्र चर्चा क्रियते न किञ्चित् अवगम्यते।
तस्य विज्ञानेन विना न किञ्चित् अवगम्यते। अत एव किञ्चित् स्थूलपरिज्ञानं, जनरल् नालेज्, स्थूलपरिज्ञानम् औट्लैन्स् इति अपेक्षितं। स्थूलतया न तु विस्तरेण विशेष सामान्यतया। स्थूलपरिज्ञानम् इत्युक्ते सामान्यपरिज्ञानं किमुच्यते तत् प्राणोपासनस्य प्राणसंवादस्य विषये प्राणसंवादविषयकं सामान्यपरिज्ञानम् अपेक्षितं। सामान्यतया विज्ञाय अत्र चर्चां कुर्यात्, तदा चर्चा अवगम्यते। विशेषविज्ञानं तु विशेषज्ञानं तु तत् मन्त्रसन्दर्भे एव, मन्त्रस्य व्याख्यानकाले तत् अवगम्यते विस्तरेण तत्र ज्ञायते। अधुना उद्गीतकर्म अधुना पठामि भाष्यम्। एतद् ज्ञानपूर्वकं पठेम। उद्गीतकर्मपदार्थकर्तृस्वरूप आश्रयणं च ज्ञानकर्मभ्यां। ज्ञानकर्म अत्रोक्तं ज्ञानञ्च कर्म च। कुतः ज्ञानकर्म इव अत्र उपदिश्यते साधनं। कर्मोपासना समुच्चयं खलु अत्र उपदेशः। कर्मसाधनम् उपासनासाधनं च। ज्ञानशब्देन उपासनमुच्यते। सो ज्ञानकर्मभ्यां ज्ञानकर्माणि अत्र कम् आश्रयन्ते? सारी ज्ञानञ्च कर्म च। ज्ञानकर्मणि इति वदामः द्विवचनं। ज्ञानकर्मणि इत्युक्ते कर्मोपासने किम् आश्रित्य अत्र वर्तेते? ಆಶ್ರಿತ್ಯ ಇತ್ಯುಕ್ತೆ ಯಾರು ಮಾಡ್ತಾರೆ ಎಂದು. ಉದ್ಗೀತ ಕರ್ಮ ಪದಾರ್ಥ ಕರ್ತು ಸ್ವರೂಪಾಶ್ರಯಣಂ. ಉದ್ಗೀತ ಕರ್ಮ ಇತ್ಯುಕ್ತೆ ಉದ್ಗೀತ ಕರ್ಮ ಅಸ್ಮಿನ್ ಸಂದರ್ಭೆ ಉಕ್ತ ಉದ್ಗೀತ ಕರ್ಮ ತದಪಿ ಅಗ್ರೆ ಆಯಾತಿ. ಉದ್ಗೀತ ಕರ್ಮ ಅನ್ಯತ್ರ ಕರ್ಮಕಾಂಡೇಪಿ अस्ति। तत्रोक्तकर्म किञ्चित् भिन्नः। अत्रोक्तं तु प्राणसंवाद आख्यायिका इत्युक्ते कथायाम् एकैक इन्द्रियाधिष्ठान देवता उद्गायति, प्राणोपि उद्गायति। अत्रस्थ उद्गानम् अन्यत्। अत्रोक्त उद्गानं कथायाम् अस्ति। तत्र इत्युक्ते अन्यत्र वेदे छान्दोग्योपनिषदप्यस्ति। तत्र उद्गानं तु कर्मरूपं। तत् सामगाने वर्तते उद्गानं। तत् कर्मरूपम् उद्गानम् अन्यत्र अस्ति सामगाने। अत्र तु उद्गानं कथायाम् अस्ति। उद्गानम् इत्युक्ते स्वव्यापारः, इन्द्रियाणां स्वव्यापारः एव उद्गानमत्र। अत एव उद्गीतकर्मपदार्थ। ಈ उद्गीतकर्मपदार्थ कर्मपदार्थस्य कर्ता कः? देवाः प्राणश्च। कथायां देवाः एव उद्गानं कुर्वन्ति। उद्गानमित्युक्ते केवलं स्वव्यापार एव। उद्गानमित्युक्ते अक्षरशः एव वस्तुतः एव उद्गानमिति न मन्तव्यं। सामगाने उद्गानमस्ति, तत् वास्तविकम् उद्गानम्। अत्र उद्गानं नास्ति, उद्गानवत् कल्पना, अत्र भावना मात्रम्। उद्गानस्य फिगरेटिव् मीनिङ्ग् एव अत्र, औपचारिक अर्थः न तु वास्तविक उद्गानम्। उद्गानशब्देन उच्यते किम्? इन्द्रियाणां व्यापारः एव, इन्द्रियप्राणानां व्यापारः एव उद्गानशब्देन उच्यते अत्र। तावदेव। यदा चक्षुः पश्यति तद् उद्गानमुच्यते। श्रोत्रं शृणोति तत् ಅಂದರೆ ಪ್ರತ್ಯೇಕಸ್ಯ ಇಂದ್ರಿಯಸ್ಯ ಸ್ವವ್ಯಾಪಾರः ಉದ್ಗಾನತ್ವೇನ ಉಚ್ಯತೆ. ಉದ್ಗಾನಕರ್ಮತ್ವೇನ ಅಯಂ ಕಲ್ಪಿತಾರ್ಥಃ ನ ತು ವಾಸ್ತವಿಕ ಉದ್ಗಾನಂ. ಅರ್ಥವಾಗ್ತಾ ಇದೆ ನಾನು ಹೇಳಿದ್ದು? ಅಂದರೆ ಉದ್ಗೀತ ಕರ್ಮ ಪದಾರ್ಥ ಕರ್ತೃಸ್ವರೂಪ ಆಶ್ರಯಣಂ. ಕರ್ತಾ ಕಃ? ಏಕೈಕ ಇಂದ್ರಿಯಾಧಿಷ್ಠಾನ ದೇವಃ. ತದಾಶ್ರಯಣಂ ಜ್ಞಾನಕರ್ಮಭ್ಯಾಂ. ಜ್ಞಾನಂಚ ಕರ್ಮ ಚ ತತ್ರ ಭವತಿ. ಏಕೈಕ ಇಂದ್ರಿಯಾಧಿಷ್ಠಿತಂ ಭವತಿ. ಅಗ್ರೆ ಗಚ್ಚಾಮः, ಅಗ್ರೆ ಸ್ಪಷ್ಟಂ ಭವಿಷ್ಯತಿ. ಕರ್ಮ ವಕ್ಷಮಾಣಂ. किं कर्म? अत्र अयम् उपासकः, अयम् उपासकः कर्म करोति। देवाः कुत्र सन्ति? अस्मत् शरीरे एव देवाः इत्युक्ते वयमेव। देवाः उद्गानं कुर्वन्ति ಅಂದರೆ ಸ್ವಕೀಯ ಇಂದ್ರಿಯ ವ್ಯಾಪಾರಂ ಕುರ್ವಂತಿ ಇತಿ ವಯಮೇವ ಕುರ್ಮಃ ಅಲ್ಲವೇ? ದೇವರಂದ್ರೆ ಯಾರು? ನಾವು ಇಂದ್ರಿಯ ವ್ಯಾಪಾರಂ ವಯಮೇವ ಕುರ್ಮಃ. अत एव अत्र कर्म ज्ञानं. कर्म कुत्र अस्ति, ज्ञानं कुत्र अस्ति अत्र उच्यते। कर्म वक्षमाणम्। अस्य ब्राह्मणस्य अन्ते
अस्य ब्राह्मणस्य अन्ते किमुच्यते मन्त्रजपलक्षणं विदित्यमानं मन्त्रजपरूपं कर्म मन्त्रजपम् अत्र उपदिश्यते तत् मन्त्रं तु सुप्रसिद्धमन्त्रः असतो मा सद्गमय तमतो मा ज्योतिर्गमय एतत् मन्त्रान् जानासि श्रुतं कुत्रचिदपि श्रुतं किम् ते एव मन्त्राः अत्रैव पठिताः इल्लिंदले बंतु तेन मंत्राणां मूलम् इदमेव बृहदारण्यकोपनिषदि तृतीय ब्राह्मणे ब्राह्मणस्य अन्ते मंत्रजपार्थं ते मंत्राः उक्ताः मंत्रजपार्थं मंत्रजपः अत्र उपदिष्टं कर्म अग्रे विस्तरेण आगमिष्यति तत् मंत्रजपं कः कुर्यादित्युक्ते अत्रोक्त प्राणोपासनं यः करोति प्राणोपासनस्य अंगभूततया एव मंत्रजपं कुर्यात् तत्तु अंगभूतकर्म तत् असतो मा सद्गमय इति मंत्राणां यो जपः स जपः अस्य प्राणोपासनस्य अंगभूतं कर्म न तु स्वतन्त्रं कर्म अत्र अंगभूतं कर्म अत्र पश्चात् कर्म वक्षमाणं कर्मज्ञाने अत्र उपदिष्टं कर्म किम् इत्युक्ते वक्षमाणं मन्त्रजपलक्षणं विदित्यमानं मन्त्रजपरूपं लक्षणम् इत्युक्ते रूपं मन्त्रजपरूपं विदित्यमानम् इत्युक्ते विधीयमानम् अग्रे विधीयमानं विदित्यमानम् इति भविष्यत्कालः विदित्स्यति इति भविष्यत्कालिकरूपं विदित्स्यमानम् इत्युक्ते अग्रे विदिश्यमानम् इति तत्र तदेतानि जपेत् इति उक्त्वा आरभते तदेतानि जपेत् असतो मा सद्गमय तमतो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय इति त्रीन् मन्त्रान् उपदिश्य तान् मन्त्रान् तेषां मन्त्राणां जपं कुरु इति तत्र विधिर्दृश्यते तत्कर्म अस्य उपासनस्य अंगभूततया कुर्यात् इक ज्ञानं किं ज्ञानं तु इदमेव निरूप्यमाणम् अत्रैव ज्ञानमुच्यते प्राणोपासनमत्र अस्मिन् ब्राह्मणे प्राणोपासनमुच्यते अन्ते ज्ञानञ्च कर्म च ज्ञानं किं प्राणोपासनं तत् अग्रे वक्षति कर्म च तत्र उक्तं कर्म एतत् कर्म च उपासनं च अत्र उपदिष्टे अनन्तरं ननु अत्र आक्षेपं करोति इदम् अभ्यारोह जपविदिशेषो अर्थवादः न ज्ञाननिरूपणपरम् अत्र अभ्यारोह जपविधिः अभ्यारोह जपमित्युक्ते देवतात्वप्राप्तये अभ्यारोहः इत्युक्ते देवतात्वप्राप्तिः आरोहणम् इत्युक्ते देवतास्थान आरोहणम् इति देवतात्वप्राप्त्यर्थम् अत्र अभ्यारोह जपविधिः विधिशेषो अर्थवादः विद्यर्थम् अयम् उक्तः असतो मा सद्गमय इति केवलम् अर्थवादः एव तत्तु अर्थवाद एव तत् किमर्थं कथं कर्म कथं भवति तत् उपासनं कथं भवति इति ब्रूते उपासना अंदरे तत्र कर्मापि कुर्यात् तत् जपे कर्मापि अस्ति उपासनमपि अस्ति कर्मापि अस्ति उपासनमस्ति अयं ब्रूते अद् केवलम् अर्थवादः तत्र उपासनं कुत्र अस्ति इति आक्षेपं करोति तस्य सन्देहं ब्रूते सन्देहं करोति इयम् अभ्यारोह जपविदिशेषो अर्थवाद एव न ज्ञानविधिपरं ज्ञाननिरूपणपरं ज्ञानमित्युक्ते उपासनम् अत्र उपासनं नोच्यते केवलं कर्मैव उच्यते इति आक्षेपं करोति कश्चन सन्देहवान् तस्य भाष्यकारः सिद्धान्ति प्रतिवचनं ब्रूते न य एवं वेद इति वचनात् तत्र य एवं वेद इत्युक्ते उपासनं जानाति इत्युक्ते उपासनं वेद ज्ञानं जानीहि इत्युक्ते तद् उपासनं भवति ज्ञानमपि भवति सन्दर्भानुगुण्येन अत्र य एवं वेद इति वचनात् स प्रश्नः प्रत्युक्तः अयं सन्देहः अपाकृतः
द्वितीयप्रश्नः अन्यं प्रश्नं करोति। उद्गीतप्रस्तावे पुराकल्पश्रवणात् उद्गीतप्रस्तावे उद्गानप्रस्तावे पुराकल्पम् इत्युक्ते प्राचीनगाथा पुरागाथा पुराकल्पश्रवणात् उद्गीतविधिपरमिति चेत् अत्र पुराकल्पः उक्तः। पुराकल्प ಅಂದರೆ ಏನಾದರೂ ಹೇಳಿದ್ದರಾ? ಪುರಾಕಲ್ಪವನ್ನು ಶ್ರುತಿಯು ಹೇಳುವುದರಿಂದ ಸ್ವಾಮೀಜಿ ಕನ್ನಡ ಅನುವಾದಂ ಪಠಾಮಿ ಸ್ವಾಮಿನಃ ಇತಿ ಉದ್ಗೀತ ವಿಧಿಪರವೇ ಅಯಂ ಆಕ್ಷೇಪಕಃ ಭೂತೆ ಅತ್ರ ಪುರಾಕಲ್ಪಸ್ಯ ಶ್ರವಣಾತ್ ಪುರಾಕಲ್ಪಶ್ರವಣಂ ಕುತ್ರ ಅಸ್ತಿ द्रष्टव्यं तत्र पुराकल्प इत्युक्ते प्राचीनकथां प्राचीनगाथाम् उपदिशति। अत एव एतत् उद्गीतकर्म इव अत्र उपासनं नास्ति इति ब्रूते। उद्गीतकर्म इव उपासनं नास्ति इति एतत्तु मीमांसा मात्रं। यद् वदामि अहं येयं चर्चा अत्र प्रवर्तते एतत्तु मीमांसा। अत्रोक्तं मन्त्राणां मीमांसया उपासनमपि उपदिष्टं न वा अत्र, अथवा कर्म इव उपदिष्टं वा उपासनम् उपदिष्टं वा भाष्यकारस्य अन्तिमनिर्णयस्तु उपासनं च कर्म च उभयमपि उपदिष्टं। पूर्वपक्षे भूते कर्म इव अस्ति, कदाचित् भूते कर्मापि नास्ति। एवं सन्देहार्थम् उच्यते। केवलं सन्देहमुत्थाप्य सन्देहवत् उक्त्वा तस्य प्रतिवचनप्रदाने किं भवति? एवम् आक्षेपपरिहारमूलकं विषयस्पष्टो भवति इति आक्षेपपरिहाररूपेण चर्चा क्रियते। आक्षेपः परिहारः अनेन किं भवति? एतादृशचर्चया विषयस्पष्टं भवति इति। अत एव अत्र उपासनं नास्ति इति आक्षेपं करोति। पुराकल्पश्रवणात् उद्गीतविधिपरम् उद्गीतविधि इत्युक्ते उद्गीतं कर्म उद्गीतं कर्म इव अस्ति इति तत्र कुत्र अस्ति? उपासनं नास्ति खलु इति आक्षेपकः। भाष्यकारः उच्यते अप्रकरणा अत्र उद्गीतमिति सामगाने उद्गीतमस्ति इति छान्दोग्ये आयाति। प्रारम्भे छान्दोग्यस्य प्रथमाध्याये प्रथमखण्डे एव आयाति। तत्र उद्गानं सामगाने यो अंशो भवति ओङ्काररूपेण सामगानस्य अंशः सामगानस्य किञ्चित् दीर्घरूपरागो भवति गानं। तत्र एकः अंशः भवति ओङ्कारपूर्वकं यद् उद्गानं क्रियते तत्र ओङ्कारस्य अंशः उद्गानम् उच्यते। तत् उद्गानं विविधकर्मसु अङ्गं भवति। अत्र पूर्वपक्षी आक्षिपति उद्गानं तु कर्म इव उद्गीतस्तु कर्म इव। अत एव अत्र उपासनं कुत्र अस्ति? भाष्यकारः भाष्यकारः प्रतिवचनं ददाति। प्रतिवक्ति अप्रकरणात् उद्गीतकर्म अत्र उद्गीतकर्मणः प्रकरणं नास्ति। इदम् उद्गीतकर्मणः प्रकरणं नास्ति। अतु उद्गीतशब्दमात्रेण अत्र उद्गीतकर्म क्रियते इति न मन्तव्यम्। उद्गीतकर्म तु अन्यत्र छान्दोग्ये सामवेदे तत्र सामवेदरूप ಅಂದರೆ सामगानरूपकर्म यस्मिन् कर्मणि यज्ञयागादिषु अन्तर्भवति तत्र भवति उद्गानकर्म। अत्र उद्गानकर्म नास्ति। कुतः? प्रकरणं कर्मणः प्रकरणं नास्ति। इदं तु उपासनाप्रकरणं। शब्द कस्यचिदपि शब्दस्य अर्थः प्रकरणानुगुण्येन अर्थः कार्यः। उपासनासन्दर्भेन उपासनार्थः, कर्मसन्दर्भेन कर्मार्थः, ज्ञानसन्दर्भेन ज्ञानार्थः। कदाचित् पश्य स एव मन्त्रः कर्मकाण्डे आयाति, उपासनकाण्डे आयाति, ज्ञानकाण्डे आयाति। यदा कर्मकाण्डे पठ्यते इत्युक्ते आयाति। कर्मकाण्डे पठ्यते चेत् कश्चन मन्त्रः कश्चन शब्दः तत् कर्मकाण्डप्रसङ्गानुगुण्येन कर्मार्थं ब्रूयात्, कर्मार्थं गृह्णीत। उपासनाकाण्डे उपासनार्थं गृह्णीत, ज्ञानकाण्डे ज्ञानार्थं गृह्णीत। अस्मिन् विषये कर्मज्ञानकाण्डयोः भेदं न कुर्वन्ति उपासकाः। यथा उदाहरणार्थं माध्वारामानुजाः कर्मज्ञानयोः भेदः एव नास्ति तेषां।
उपनिषदः अपि उपासनमेव उपदिशन्ति, उपासनमपि कर्म इव तेषां। यद्यपि ज्ञानशब्देनैव ज्ञानशब्देन उपासनामात्रं गृह्णन्ति, यथा अद्वैतिनः वस्तुतन्त्रं ज्ञानं ब्रुवन्ति, वस्तुतन्त्रं ज्ञानं ब्रुवन्ति, तन्न गृह्णन्ति। वस्तुतन्त्रं ज्ञानमिति उपनिषत्सु वस्तुतन्त्रं ज्ञानम् उपदिष्टं, तेन ज्ञानेन फलं प्राप्यते। ब्रह्मणः ज्ञानेन ब्रह्मत्वं प्राप्यते, तेन मोक्षं सिद्ध्यति इति यो उपदेशः अद्वैतसिद्धान्ते अस्ति। अयं सिद्धान्तः न जानन्ति, ओके, न जानन्ति चेत् न जानन्तु नाम तेषां सम्प्रदाये नास्ति, किन्तु अद्वैतीनां व्याख्यानं श्रुत्वा वा अवगच्छेयुः, अहो वस्तुतन्त्रं ज्ञानमपि उपदिष्टमिति। ತನಗೆ ಗೊತ್ತಿಲ್ಲದಿದ್ದರೂ ಇನ್ನೊಬ್ಬರು ಹೇಳಿದ ನಂತರ ಆದರೂ ಯೋಚನೆ ಮಾಡಬೇಕೇ? अन्यस्मात् श्रुत्वा वा चिन्तनं कुर्यात्। किन्तु न चिन्तयित्वा किं कुर्वन्ति, तत् परित्यजन्ति एव। तत् परित्यजन्ति, न किञ्चित् चिन्तयन्ति, तन्नास्ति इव मन्यन्ते। वस्तुतन्त्रं ज्ञानम् उपनिषत्सु नास्ति एव। पश्य, अद्वैतिनाम् अन्येषाम् अयं भेदः, अतिमुख्यभेदः। वस्तुतन्त्रं ज्ञानम् उपनिषत्सु नोपदिष्टमेव। अत एव ते मन्यन्ते कर्मकाण्डस्तु केवलकर्म, उपनिषद आरण्यकादिस्तु ज्ञानकाण्डमित्युक्ते उपासनाकाण्डमेव तेषां दृष्ट्या। ज्ञानशब्दस्य अर्थः उपासनमेव। तेन किं भवति, कर्मकाण्ड ज्ञानकाण्डमित्युक्ते ज्ञानमित्युक्ते उपासनं, तदपि कर्मैव। ज्ञानकाण्डमित्युक्ते तेषाम् अभिप्रायेण, तेषां दृष्ट्या ज्ञानमित्युक्ते उपासनमेव। तेन किं भवति, उपासनमपि कर्म, कर्मापि कर्म, उभयमपि कर्मैव। अत एव सर्वोऽपि वेदः कर्मपर एव। तेषाम् अभिप्रायेण कर्म इत्युक्ते शारीरिकं कर्म, उपासनमित्युक्ते मानसं कर्म, उभयमपि कर्म इव। अत एव सर्वोऽपि वेदः केवलं कर्ममात्रम् उपदिशति। अतः कर्म उपासनं, मानसं कर्म, शारीरं कर्म उपदिशति, वस्तुतन्त्रं ज्ञानं नास्त्येव। यदा शङ्कराचार्यात् पूर्वकालीनापि आचार्याः वस्तुतन्त्रं ज्ञानम् उपनिषत्सु अस्तीति गृहीत्वा एव उपादिशन्। यदा भाष्यकारः अत्र वस्तुतन्त्रं ज्ञानमस्ति, उपनिषत्सु अस्ति स्पष्टं पश्य, ज्ञानेनैव अहं ब्रह्म अभूवं, यो ब्रह्मवित् ब्रह्म जानाति, ज्ञानमात्रेणैव मुक्तः इति अत्र उपनिषत्सु उपदिष्टं दृश्यते। अत एव अत्र ज्ञानमस्ति इति शङ्कराचार्येण यदा व्याख्याते सति ते किं कुर्वन्ति, बौद्धात् आनीतं तादृशम् अस्मत् वेदे नास्त्येव। अद्वैतिनां यद् व्याख्यानं वस्तुतन्त्रज्ञानम् उपनिषत्सु वेदे नास्त्येव। तत् केवलं बौद्धात् आनीतं शून्यवादम् इत्यादिकं यत्किञ्चिदेव वर्णयन्ति। वस्तुतन्त्रं ज्ञानम् अत्र उपनिषदेव अस्ति। प्रदर्शिते सति ते अवजानन्ति, अवगणयन्ति, तथा विचारमपि न कुर्वन्ति, अवगणयन्ति एव, नास्ति इति अवगणयन्ति, केवलम् उपासनमेव अस्ति। न केवलम् अवगणयन्ति, किन्तु यद् वस्तुतन्त्रज्ञानम् उपनिषत्सु अस्ति इत्युक्ते तत् बौद्धानाम् अनुकरणम् अथवा बौद्धानां किमुच्यते अनुकरणं न। ಅದಕ್ಕೇನೋ ಶಬ್ದ ಹೇಳ್ತಾರಪ್ಪ, ಸಂಸ್ಕೃತ ಶಬ್ದ, ಅನುಕರಣಮೇವ। बौद्धपक्षस्य अत्र आरोपणं वेदे, तदानीय अत्र वेदे आरोप्यते। अनेन किं अन्यत् किं ब्रुवन्ति इत्युक्ते शङ्कराचार्यस्य वैदिकसम्प्रदायो नासीत्। तेषाम् ಅಂದರೆ ज्ञानसम्प्रदायः ततः पूर्वं गुरवः नासन्, ज्ञानसम्प्रदाय एव नास्ति। केवलं पूर्वं बौद्धः आसीत्, बौद्धः सन् वेदसम्प्रदाये प्रविष्टः, बौद्धार्थम् अत्र उपनिषत्सु आरोपयति। तर्हि गुरुमुखात् नादीतं वस्तुतन्त्रं ज्ञानम् उपनिषत्सु अस्ति इति, तत् वस्तुतन्त्रं ज्ञानं स्वगुरुमुखात् नादीतं, गुरुसम्प्रदायात् नागतं।
अनेन किं ब्रुवन्ति एते उपनिषत् सम्प्रदाये वैदिकसम्प्रदाये वस्तुतन्त्रं ज्ञानं पूर्वकाले अपि नासीत्, केवलं बौद्धादेव आनीतं, पूर्वं नासीदेव. ಇದು ಸತ್ಯವಾ? ಇದು ಸತ್ಯವಾ? ಹೀಗೆ ಮಾತಾಡ್ತಾರೆ ಅವರು. किन्तु भाष्यकारः बौद्धानां प्रशंसापूर्वकं कुत्रचिदपि न ब्रूते. कुत्रचिदपि सर्वं केवलम् उपनिषद्मन्त्रान् आश्रित्यैव स्वकीयव्याख्यानं यद्यद् व्याख्यानं करोति, यद्यद् निरूपयितुं प्रयतते, तत्सर्वमपि केवल उपनिषत् बलात्, पुराणबलात्, भगवद्गीताबलात्, पुराणबलात्, महाभारत, भगवद्गीता, उपनिषत्तु, ब्रह्मसूत्रादि बलादेव, सम्प्रदायबलादेव व्याख्यानं कुर्वन्ति. प्रत्येकस्य अर्थस्य सम्प्रदायम् उपनिषत् मन्त्राः सम्प्रदायम् एतदेव आश्रयं कृत्वा व्याख्यानं कुर्वन्ति, व्याचक्षते. अत एव बौद्धस्य प्रस्तावः एव नास्ति. बौद्धान् तु पूर्वपक्षीकृत्यैव लिखन्ति. ಭಾಷಾಕಾರರು ಹೇಳಿದ ಒಂದೊಂದು ತನ್ನ ಅಭಿಪ್ರಾಯಕ್ಕೆ ಎಲ್ಲಿಯೂ ಉಪನಿಷದಃ ಭಾಷ್ಯಾತ್ ಪ್ರಮಾಣಂ ಕುತ್ರಚಿದಪಿ ನ ದರ್ಶಯಂತಿ. ಸರ್ವಮಪಿ ಯದ್ಯದ್ ಬ್ರೂತೆ ತಸ್ಯ ಪ್ರಮಾಣಂ ತು ಅಸ್ಮತ್ ಶಾಸ್ತ್ರಾದೇವ ಆನೀಯ ಬ್ರೂತೆ. ತತ್ರ ಪ್ರಮಾಣಂ ಅತ್ರೈವ ಅಸ್ತಿ. ಅದರಿಂದ ಏನಾಗ್ತದೆ, ಅವರೇ ಸಂಪ್ರದಾಯ ವಿಚ್ಛಿನ್ನವಾಗಿ ಈ ಜ್ಞಾನ ಸಂಪ್ರದಾಯ ಅವರಿಗೆ ಗೊತ್ತಿಲ್ಲವೋ ಕಲ್ಕೊಂಡರೋ ಅದು ಎಲ್ಲೋ ಮಿಸ್ ಆಗಿಬಿಟ್ಟರವರು. बट उपासना संप्रदाय रामानुजमाध्वादीनां तेषां यद् उपासनोपदेशः अस्ति तत् उपनिषत्सु अस्ति, तत् भाष्यकारैः अङ्गीकृतं. तेषां सिद्धान्तः उपनिषत्सु उपासना प्रसंगेषु अस्ति इति अङ्गीकृतं, किन्तु ज्ञानमप्यस्ति एतावदेव उच्यते भाष्यकारेण. किन्तु ते सर्वत्र उपासनमेव अस्ति, ज्ञानं नास्त्येव इति वदन्ति. इदु भेदः. ಅಂದರೆ ನಮ್ಮ ವೇದವನ್ನೇ ಅವರು ಅಪವ್ಯಾಖ್ಯಾನ ಮಾಡ್ತಾ ಇದ್ದಾರೆ ಅಲ್ಲವೇ? ಇಲ್ಲಿ ನಾವು ಬೌದ್ಧರಿಂದ ತರುವುದು ಪ್ರಸಕ್ತೇ ಇಲ್ಲ. ಅಸ್ಮತ್ ಇಲ್ಲಿ ಶಂಕರರಿಗೆ ತನ್ನ ಪೂರ್ವಾಚಾರ್ಯರನ್ನು ಪ್ರಸ್ತಾವನೆ ಮಾಡ್ತಾರೆ. ಪೂರ್ವಾಚಾರ್ಯಾः ಆಸನ್ ಉಪನಿಷತ್ಸು ಏವ ಪ್ರಮಾಣಾನಿ ಲಭ್ಯಂತೆ, ಭಗವದ್ಗೀತಾಯಾಂ ಲಭ್ಯತೆ, ಪುರಾಣೇಷು ಮಹಾಭಾರತಾದಿ ಗ್ರಂಥೇಷು ಲಭ್ಯತೆ, ಅತ್ರೈವ ಲಭ್ಯತೆ ವೈ ಅಸ್ಮತ್ ಸಾಂಪ್ರದಾಯಿಕ ಗ್ರಂಥೇಷು ಶಾಸ್ತ್ರೇಷು ಏವ ಪ್ರಮಾಣಂ ಲಭ್ಯತೆ ಸರ್ವತ್ರ. वस्तुतन्त्रज्ञानस्य समयो अभूत् अल्लवे? अतएव एतत् अग्रे श्वो वक्ष्यामि. अप्रकरणात् इत्युक्ते उद्गीतस्य च अन्यत्र विहितत्वात् एतदुक्त्वा त्यजामि. विद्याप्रकरणत्वाच्च अस्य इष्टे साकु. ಅಂದರೆ ಉದ್ಗೀತಸ್ಯ ಚ ಅನ್ಯತ್ವ ಕರ್ಮಕಾಂಡೆ ವಿಹಿತತ್ವಾತ್ ಅಸ್ಯ ತ ಉಪಾಸನಾ ಪ್ರಕರಣತ್ವಾತ್ ಅತ್ರ ತು ಉಪಾಸನಮೇವ ಗ್ರಾಹ್ಯಂ ನ ತು ಕರ್ಮ. ಉದ್ಗೀತ ಕರ್ಮ ಇತಿ ನೋಕ್ತಂ. अत्र उद्गीत नाम्ना उपासनमुच्यते न तु उद्गीतरूप कर्म, तदन्यत्र उच्यते इति भाष्यकारस्य अभिप्रायः. ओम शान्तिः शान्तिः शान्तिः.